ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. శ్రీ పద్మావతి స్తోత్రం. విష్ణుపత్ని జగన్మాతః విష్ణువక్షస్థలస్థితే పద్మాసనే పద్మహస్తే పద్మావతి నమోస్తుతే. वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे पद्मे रमे लोकमातः पद्मावति नमोऽस्तुते. कल्याणी कमले कान्ते कल्याणपुरनायिके कारुण्यकल्पलतिके पद्मावति नमोऽस्तुते. सहस्रदलपद्मस्ते कोटिचन्द्रनिभानने पद्मपत्रविशालाक्षी पद्मावति नमोऽस्तुते. सर्वज्ञे सर्ववरदे सर्वमङ्गलदायिनी सर्वसम्मानिते देवी पद्मावति नमोऽस्तुते. सर्वहृद्दहरावासे सर्वपापभयापहे अष्टैश्वर्यप्रदे लक्ष्मी पद्मावति नमोऽस्तुते. देहि मे मोक्षसाम्राज्यम् देहि त्वत्पाददर्शनम् अष्टैश्वर्यं च मे देहि पद्मावति नमोऽस्तुते. नक्रश्रवणनक्षत्रे कृतोद्वाहमहोत्सवे कृपया पाहि नः पद्मे त्वद्भक्तिभरितान् रमे. इन्दिरे हेमवर्णाभे त्वां वन्दे परमात्मिकां भवसागरमग्नं मां रक्ष रक्ष महेश्वरी. कल्याणपुरवासिन्यै नारायण्यै श्रियै नमः. श्रुतिस्तुतिप्रगीतायै देवदेव्यै च मङ्गलम् इति श्रीपद्मावती स्तोत्रम्.